हस्ते जलमादाय ओं मध्यम चरित्रस्य विष्णु ऋषि महालक्ष्मीर्देवता पुष्णिक छंदः शाकंभरी शक्ति दुर्गा बीजम वायुस्तत्वम यदुर्वेद स्वरूपम श्री महालक्ष्मी प्रीत्यर्थम मध्यम चरित्र पाठे विनियोगः ध्यानम् ओम अक्षस्रक् परशुंगदेशु कुलिशं पद्मं धनुष्कुंडिकां दंडां शक्तिमसीं च चर्म जलजं घंटां सुराभाजनं शूलं पास सुदर्शने च दतिं हस्तैः प्रसन्नाननां सेवे सैर्विमर्दनीमिह महालक्ष्मीं सरोजस्थिताम् ओम ह्रीं ऋषिरुवाच देवासुरमदुद्धं पूर्णमब्ध शतं पुरा महिषे असुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यै देवसैन्यं पराजितं जित्वा च सकलान् देवा निद्रो भुन्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गदास्तत्र यत्रेष गरुणौधजौ यथावृतं तयोस्तस्मन्महिषासुरचेष्टितं तीर्थसा कथयामासुरदेवाभिस्थिरं सूर्येन्द्राग्न नीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवावतिष्ठते स्वर्गा निराकृता सर्वे तेन देवगणाभिः विचरन्ते तया मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वं वरारि विचेष्टितं शरणं वः प्रपन्नास्मो बधस्तस्य विचिन्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्तः निश्चक्रां महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं स्वमस्तेजं तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तीं पर्वतं दस्युस्त्रेष्ठुरास्त्रत्र ज्वाला व्याप्त दिगंतरम अतुलम तत्र तत्तेज सर्वजीव शरीरजम एकस्तं तन्न भून्नारी व्याप्त लोकत्रयं तुषा यद्भुच्छाम्भवं तेजस्तेन जायन्तन्मुखं याम्येन च भवान् केशा बाहो विष्णु तेजसा सौम्येन स्तनयोर्युग्मं मध्यं चन्द्रेण चाभवत् वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौवेरेण च नासिका तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा नयनतृतीयं यज्ञे तथा पावक तेजसा भ्रुवौ च सन्ध्योस्तेजश्रवणानिलयस्य च भ्रुवौ च सन्ध्योस्तेजश्रवणानिलयस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशि समुद्भवां तां विलोक्य मुदं प्रापुरा महिषार्दिताः स्थूलं शूलाद् निष्कृष्य ददौ तस्यै पिनाघ्रित् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्ति ददौ तस्यै हुतासनः मारुतो दत्तवांश्चापं बाणपूर्णे तथा सुधि वज्रमिन्द्र समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावधाज्ञात् कालदण्डादमोदण्डं पाशं चाम्बु पतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुं समस्तरोम कूपेषु निजस्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च चाम्बरे चूड़ामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वासु नुपुरौ विमलौ तद्वग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दर्शनम् अमलान् पङ्कजां मालां शिरसिश्चापराम् अददज्जलधिस्तस्मै पङ्कजं चाति शोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सूर्यापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरेप्सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननाड्योच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायताति महता प्रतिशुद्धोन्महानभूत् चक्षुभुः सकलालोका समुद्राश्च च कंपिरे चचाल वसुधा चेलु सकलाश्च महीधराः जयति देवाश्च मुदा तामोचु सिंहवाहिनीं तुष्टुर्मुनेश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरार्यः सन्नद्धा किल सैन्यास्ते समुत्तस्थो हृदायुधाः आकिमेदित क्रोधादा भाष्यं महिषासुरः अभ्यधावत्तं शब्दम् अशेषैरसुरैवृतः स ततस्तो देवीं व्याप्तलोकत्रयन्तुषा पादाक्रान्त्या नतभुवं किरीटो लिखिताम्बरां
क्षोभिता शेष पातालान् धनुर्जानि स्वनिताम् दिशो भुजसहस्रेण समन्ताद् व्याप्त संस्थाम् ततः प्रवृद्धे युद्धं तया दिव्या सुरदृशाम् शस्त्रास्त्रै बहुधा मुक्तैरादीपीति दिगन्तरम् महिषासुरसेनानि चिक्षुराक्षो महासुरः युधे चामर्चान्यैश्चतुरङ्ग बलान्वितः रथानामयुतैर्खड्भिरुरग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनु पञ्चाशद्भिश्च निरुतैर्लिजसोमा महासुरः अयुतानां शतैर्खड्भिर्वास्कुलो युधिरेणे गजबाजी सहस्रो गैरनेकै परिवारतः वृतो रथानां कोट्या च युद्धे तस्मिन् युद्धतः बिडालाख्यो युतानां च पञ्चाशद्भिरथायुधैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुत्सो रथनागभैर्विदाः युधे संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैषु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्रासुन् महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधे संयुगे देव्या खड्गैः परशुपट्सैः केचिच्च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तु प्रचक्रुमुः सापि देवी तदस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तान्ना देवी स्तूयमाना सुरर्षिभिः मोचासुरदेहेषु शस्त्राण्यस्त्राणि च स्वरे सोऽपि क्रुद्धो दुष्टुतो देव्या वाहन केसरी चचारासुर सैन्येषु वनस्वीभूतासनः निश्वासान्मुचेयांश्च युध्यमान रणिम्बिका त एव सद्यः सम्भूता गणा शतसहस्रशः योधस्ते परशुर्भिन्दिपालासि पट्टसैः नासन्तो शूरगणान् देवी शक्त्युपबृन्ताः अवादयन्त पटहान् गणासङ्घास्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्ध महोत्सवे ततो देवी त्रिशूलेन गदया शक्तिपृष्ठभिः खड्गादिभिश्च शस्त्रो निजगान महासुरान् पातयामाश्चैवान्यान् घण्टास्वन विमोहितान् असुरान् भूयिपाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्युधा कृता क्षीणैः खड्गपाथैस्तथा परे विभोतिता निपातेन गदया भुविशेर्ते बेमुश्च केचिद् रुद्रं मिश्रेण विसम्मताः केचिद् निपतिता भूमौ भिन्ना शूलेन वक्षसे निरन्तरा सरौर्घेण कृता केचिद् द्रणाजिरे सेनानुकारिणः प्राणान् मुचुस्ते सार्धना केषाञ्चित् वावच्छिन्ना छिन्नग्रीवास्तथा परे शिरांशुपेतुरन्येषां मन्ये मध्ये वितारिताः विच्छिन्न जंघास्तु परे पेतुर्भ्यां महासुराः एकवावश्चिच्छरणा केचिद् दिव्या द्विधा कृता छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायुर्देव्या गृहीता परमायुधाः न ऋतुश्चापरे तत्र युद्धे तूर्यलयास्थिता कबन्धाः छिन्न शीर्षः खड्गशक्तृष्णिपाणयः तिष्ठ तिष्ठेति भासन्ते देवी मन्ये महासुराः पातितैरथनागाः स्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्सा भूस्संहारणः शोणितोद्या महानद्या सद्यस्तश्च पशुस्वुः मध्ये चासु सैन्यश्च वारणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्निष्ठ्यं यथा वर्णिस्त्रीणदारु महाचयम् स च सिंहो महानादमुस्सिन्धुतकेसरः शरीरेभ्यो मरारीणामसूनीव विचिन्वते देव्या गणैश्चितैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुर्षुर्देवा पुष्पवृष्टिमुचो दिवि ओम श्री जगदम्बार्पणमस्तु।